श्रीलक्ष्मी कवचम्। लक्ष्मी मे चाग्रतः पातु, कमला पातु पृष्ठतः। नारायणी शीर्षदेशे, सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यंगे, रामेश्वरी सदावतु। विशालाक्षी योगमाया, कौमारी चक्रिणी तथा। जयदात्री धनदात्री, वासाक्षी मालिनी शुभा। हरिप्रिया हरिरामा, जयंकरी महोदरी। कृष्णपरायणा देवी, श्रीकृष्ण मनमोहिनी। जयंकरी महारौद्री, सिद्धिदात्री शुभंकरी। सुखदा मोक्षदा देवी, चित्रकूटनिवासिनी। भयं हरतु भक्तानां, भवबन्धं विमुञ्चतु। कवचं तन्महापुण्यं, यः पठेद् भक्तिसंयुता। त्रिसन्ध्यमेकसन्ध्यं वा, मुच्यते सर्वसङ्कटात्। कवचास्य पठनं, धनपुत्रविवर्धनं। भीतिविनाशनं चैव, त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालेख्य, रोचना कुमकुमेन तु। धारणाद् गलदेशे च, सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं, धनार्थी लभते धनं। मोक्षार्थी मोक्षमाप्नोति, कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं, वन्ध्या च गर्भिणी भवेत्। धारयेत् यदि कण्ठे च, अथवा वामबाहुके। यः पठेत् नियतो भक्त्या, सः एव विष्णुवद् भवेत्। मृत्युव्याधिभयं तस्य, नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि, शृणुयाच्छावयेदपि। सर्वपापविमुक्तः स, लभते परमां गतिं। सङ्कटे विपदे घोरे, तथा च गहने वने। राजद्वारे च नौकायां, तथा च रणमध्यतः। पाठनाधारणादस्य, जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या, त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु, दीर्घायुष्कं यशस्विनी। शृणुयाद् यः शुद्धबुद्धया, द्वौमासो विक्रवक्त्रता। सर्वान् कामान् वाप्नोति, सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा, त्रिमासं श्रवणं यदि। रोगिरोगाद् विमुच्यते, पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च, अथवा ताळपत्रके। स्थापयेन नित्यं गेहे, नाग्निचौरभयं क्वचिन्। शृणुयाद् धारयेद्वापि, पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन्, प्रसन्नः सर्वदेवतः। बहुना किमिहोक्तेन, सर्वजीवेश्वरेश्वरी। आद्याशक्तिः सदा लक्ष्मीः, भक्तानुग्रहकारिणी। धारके पाठके चैव, निश्चला निवसेत् ध्रुवम्। श्रीलक्ष्मी कवचम्। लक्ष्मी मे चाग्रतः पातु, कमला पातु पृष्ठतः। नारायणी शीर्षदेशे, सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यंगे, रामेश्वरी सदावतु। विशालाक्षी योगमाया, कौमारी चक्रिणी तथा। जयदात्री धनदात्री, वासाक्षी मालिनी शुभा। हरिप्रिया हरिरामा, जयंकरी महोदरी। कृष्णपरायणा देवी, श्रीकृष्ण मनमोहिनी। जयंकरी महारौद्री, सिद्धिदात्री शुभंकरी। सुखदा मोक्षदा देवी, चित्रकूटनिवासिनी। भयं हरतु भक्तानां, भवबन्धं विमुञ्चतु। कवचं तन्महापुण्यं, यः पठेद् भक्तिसंयुता। त्रिसन्ध्यमेकसन्ध्यं वा, मुच्यते सर्वसङ्कटात्। कवचास्य पठनं, धनपुत्रविवर्धनं। भीतिविनाशनं चैव, त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालेख्य, रोचना कुमकुमेन तु। धारणाद् गलदेशे च, सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं,
धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कंठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या सः एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पाठनाधारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी शृणुयाद् यः शुद्धबुद्धया द्वमासो विक्रवक्त्रता सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगिरोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचिन् शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आध्यासक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् श्रीलक्ष्मी कवचम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री वासाक्षी मालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालेख्य रोचना कुमकुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कंठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या सः एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पाठनाधारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी शृणुयाद् यः शुद्धबुद्धया द्वमासो विक्रवक्त्रता सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगिरोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके
स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचिन् शृणुयाद धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्यासक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम्। श्रीलक्ष्मीकवचम्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री वासाक्षी मालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालेख्य रोचना कुमकुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कंठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या सः एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पाठनाधारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी शृणुयाद् यः शुद्धबुद्धया द्वमासो विक्रवक्त्रत सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगिरोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचिन् शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्यासक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम्। श्रीलक्ष्मीकवचम्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री वासाक्षी मालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु
कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुत त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालेख्य रोचना कुमकुमेन तु धारणाद् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेत् यदि कंठे च अथवा वामबाहुके यः पठेत् नियतो भक्त्या सः एव विष्णुवद् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पाठनाधारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनी शृणुयाद् यः शुद्धबुद्धया द्वमासो विक्रवक्त्रता सर्वान् कामान् वाप्नोति सर्वबन्धाद् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगिरोगाद् विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताळपत्रके स्थापयेन नित्यं गेहे नाग्निचौरभयं क्वचिन् शृणुयाद् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत्।